या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। न मंत्र न जंत्र तदपि च न जाने स्तुतिमः न चावनं ध्यान तदपि च न जाने स्तुतिकथां न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने माता त्वननुसरण क्लेशं हरणं विधेर ज्ञानेन द्रविण विरगेण लसतया विधेया सख्यत्वा भवचरणचर्यातुतिर्भुतं तदितत्त्वक्षन्तव्या जननी सकलधारिणी शिवे कुपुत्र जायेत कुचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननी बहवः सन्ति सरलः परं तेषामध्ये विरोधलभुतवंशतां मदीयं त्यागः समचितमिदं न तव शिवे कुपुत्र जायेत कुचिदपि कुमाता न भवति जन्ममाता माता तव चरणसेवा न रचिता न वादत्वा देवी द्रविणमपि भूयस्तव मयां तथापि त्वो स्नेह मयि निरुपमजप्रगुरसे कुपुत्र जायेत कुचिदपि कुमाता न भवति परित्यक्ता देवा विवेथा विधिसेवकुलदयां मया पञ्चाशीते रधिकमपनीते तु वयसि इदानीं चिन्माता तव दति कृपाणाभिभवितां निरालम्बो लम्बो दरदनि निकजानि शरणं स्वपाको जलपाको भवति मधुपाकूपमगिरां निरातङ्को रङ्क विहरति चिरं कोटिगणगैः तव वर्णे धरणे विशति मनोवर्णे परमिदं जनाको जानीते जननी तपोनीया जपविधौ चिताभस्मालेपा गरणमसनं दिक्पटधरां जटाधारे कण्ठे भुजगपतिहारे पशुपते कपाले भूतेश भजते जगति सैकं पदवी भवानी त्वत्पाणि ग्रहण परिपाटे पविदं नमख्यस्य काङ्ख्या भव विभववाञ्छा विजनमे न विज्ञानापेक्ष्या शशिमुखी सुखे च विनपुनम् अतस्त्वा सञ्जाते जननि जननं जातो मम वै मृडानि रुद्राणि शिव शिव भवानी तेजवदम् नाराधितासि विधिना विविधोपचरै किरुह्य चिन्तना परै न कृत वचभिः श्यामे त्वमेव यदि किञ्चन माद्यं नाथे धस्ते कृपामुचितमं वरं तवैव आपसुमग्ना स्मरणतु दिया करविदुर्गे करुणान्नवेशि नैतच्छटतु मम भावयथां हृदयदुर्सादा जननि स्मरन्ति जगदम्बा विचित्रमन्त्रङ्गे परिपूर्ण करुणास्ति चिन्मयी
अपराध परंपरा परं नहिमत समुख्यपकिसुतम् मत्समां पातकिलास्ते पापाग्नितोत्तं समरहि एवं ज्ञात्वा महादेवे यथा योग्यं तथा गुरु इति शंकराचार्य विरचित भाषन्ति दिव्य परादक्षमापनं स्तोत्र संपूर्णम्।